श्रीसङ्कटमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय
प्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थेककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थेककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः
प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदाभिभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदाभिभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा
महेश्वरेण रचितं मारुतेश्चरणैर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थेककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय
प्रिय उपेति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थेककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थेककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः
प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा
महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदक
प्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थेककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधुरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थेककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोऽधिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः
प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारिधोत्तरवरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतिनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतिः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितम्।